समस्त जगतां रामं विना का गतिः। रामेण प्रतिहन्यते कलिमलं रामाय कार्यं नमः। रामात्रस्यपि कालभीमभुजगो रामस्य सर्वं वशे। रामे भक्तिरखण्डिता भवतु मे रामत्वमेवाश्रयः। राकारोच्चारमात्रेण मुखान्निर्याति पातकम् पुनः प्रवेशनाशार्थं मकारोऽस्ति कपाटवत्। भगवन्तं श्री रामचन्द्रं नत्वा भगवन्तं श्री सोमनाथं नत्वा अद्य अस्माभिः श्री वाल्मीकि महर्षेः परिचयः तत्कृतेः रामायणस्य च परिचयः इत्यस्मिन् विषये किञ्चित् अध्ययनं क्रियते। विद्याव्यासङ्गः क्रियते, आदानप्रदानं क्रियते। कोऽस्ति महर्षि वाल्मीकिः, कीदृशी च आदिकवेः प्रथमा कृतिः इत्यस्मिन् विषये अस्माभिः शास्त्रानुगुणं किञ्चित् अवगन्तव्यमस्ति। अतः समेषां पुराणेतिहासरसिकानां शास्त्ररसिकानां हृदि स्थितं परमात्मानं नत्वा ताञ्च स्मृत्वा अस्माभिः एतस्मिन् विषये कश्चित् प्रवेशः इदानीं क्रियते। श्री वाल्मीकिः नाम एको ब्रह्मर्षिः। प्रायः भारतीयाः जानन्ति कोऽयं महर्षि वाल्मीकिः इति। रामायणस्य रचयिता आदिकविः, रामचरितं येन लिखितं स कविः। किन्तु अयं दश प्रचेतस्सु दशमः प्रचेताः आसीत् इति अध्यात्मरामायणे यद् लिखितमस्ति तदनुगुणम् अस्माभिः किञ्चित् ज्ञेयम्। अन्येषां शास्त्राणां सन्दर्भानुगुणं किञ्चित् ज्ञेयम्। तर्हि प्रचेतसः मरणान्ते अयं दशमः प्रचेताः विप्रकुले समुत्पन्नः। यस्मिन् कुले समुत्पन्नः तस्य बालकस्य पितृभ्यां सह वनं गत्वा तपः तप्तुं पितृभ्यां सह अयं बालकः प्रस्थितः। कालक्रमेण तादृशं जातं यत् माता च पिता च पितरौ तं बालकं तस्मिन् वनेव संस्थाप्य प्रतिनिवृत्तौ गृहमागतौ। बालकस्तु तत्रैव आसीत्। बाल्यावस्थायां वाल्मीकि महर्षेः एकं नामधेयमासीत् रत्नाकरः। अतः रत्नाकरः इति नामाख्यः अयं बालकः वनेव स्थितः। पितरौ प्रस्थितौ इति अयं बालकः न जानाति। किन्तु यदा वने सः पश्यति यत् मम पितरौ इदानीम् अत्र न स्तः, तदानीं कश्चित् एकः भिल्लः तत्र आगत्य तस्य बालकस्य रक्षणाय पोषणाय आश्वासनं ददाति। किन्तु येन सह संसर्गः सञ्जातः सः भिल्लः स्वक्षेत्रे एव तं बालकं नयति। अतः अयं बालकः अपि चौर्यकर्मणि, भिल्लकर्मणि, परपीडनकर्मणि प्रवृत्तः अनेन भिल्लेन कारितः, न तु जातः। अनेन कर्मणा एव तस्य बालकस्य इदानीं किञ्चित् जीवनम् अग्रसारितं भवति। एकदा कस्यचित् महर्षेः संसर्गः भवति कालक्रमेण। बाल्यावस्थां त्यक्त्वा अयं बालकः ज्येष्ठो भूत्वा गृहस्थाश्रमं प्रविष्टः।
भिल्लस्य गृहे ये सभ्याः आसन् तेषां रक्षणाय अनेन चौर्यकर्मणा एव स्वव्यापारः कृतः। किन्तु सहसा एकवारं तस्मिन्नेव वने कस्यचित् महर्षेः संसर्गः भवति। अयं रत्नाकरः भिल्लमार्गदर्शने चौर्यकर्मणि प्रवृत्तः। महर्षये कथयति, भवतः पार्श्वे यदस्ति तद्दीयताम्, नान्यथा व्यापादयिष्ये, मारयिष्ये। तदानीं सः महर्षिः कथयति, यदपेक्षते मत्पार्श्वे यदस्ति तदहं दास्यामि, किन्तु तत्पूर्वं कथयतु एतत् कर्म त्वया किमर्थं क्रियते। सः वदति, अधिकः वार्तालापः मास्तु, मम परिवारस्य पालनाय पोषणाय रक्षणाय मया एतत् क्रियते। महर्षि पुनः प्रत्यवदति, तर्हि अनेन कर्मणा यत् पापं समुत्पन्नं भवति तस्मिन् पापकर्मणि अपि ते सहभागिनः सन्ति वा न, तत् त्वं जानासि। अयं वदति, तत्तु अहं न जाने। तर्हि महर्षिः कथयति, तद् ज्ञात्वा एकवारम् आगच्छ, परिवारं पृष्ट्वा आगच्छ, अहम् अत्रैव स्थितोऽस्मि, तव पापकर्मणि अपि ते सहभागिनः सन्ति इति ते स्वीकुर्वन्ति चेत् मत्पार्श्वे यदस्ति त्वं यदिच्छसि तदहं दास्ये। महर्षि तत्रैव वने स्थितः भवति। अयं गृहं गत्वा परिवारेण सह वार्तालापं कृत्वा सः पृच्छति, यत् मया इदं पापकर्म क्रियते, अनेन कर्मणा भवतां भोजनादिकं सर्वं भवति, तर्हि अस्मिन् पापकर्मणि भवन्तः सहभागिनः सन्ति वा न। तदानीं परिवारस्य एकस्य जनस्य मुखात् एकं वाक्यं निस्सरति, पापं तवैव तत्सर्वं वयं तु फलभागिनः। यत् पापकर्म क्रियते तत्तु तवैव अस्ति, तस्मिन् पापकर्मणि वयं सहभागिनः न स्मः। एतत् श्रुत्वा अयं खिन्नः भवति, दुःखितः भवति। पुनः वनं गत्वा महर्षेः सान्निध्यं लब्ध्वा सर्वं स्वयमेव प्राप्नोति, अवगच्छति। महर्षिणा अयं मन्त्रमेकं प्राप्नोति, राम इति। तपः तप्त्वा मन्त्रजपार्थं सः उपविष्टः भवति। बहु कालः गच्छति। यस्मिन् स्थाने वने उषित्वा स्थित्वा अयं तपः करोति, तत्रैव एकः वल्मीकः भवति। धूलिधूसरितः अयम् आच्छादितः भवति। पश्चात् अत्र द्विविधा कथा लभ्यते। एका कथा अस्ति, वरुणः तत्र आगत्य वृष्ट्या तस्मात् वल्मीकात् एनं निष्कासयति। कालान्तरे अयं तु तपसि वर्तते, किन्तु द्वितीया एका कथा तादृशी वर्तते यत् सप्तर्षयः तत्र आगच्छन्ति, हस्ते जलं गृहीत्वा जलाञ्जलिप्रक्षेपेण तस्मात् वल्मीकात् एतस्य तपस्वी जनस्य बहिरागमनं भवति। अतः वल्मीकात् भवः, वल्मीके भवः इति कृत्वा एतस्य नामाभिधानं वर्तते वाल्मीकि। तद्धितरूपं वर्तते छात्राणां ज्ञानाय। अतः वृष्ट्या निर्गतः, मुनिभिः निष्कासितः, तेन कारणेन अयं वाल्मीकि इति नाम्ना प्रथितः प्रसिद्धश्च सञ्जातः। छात्राणां ज्ञानाय अहं कथयामि यत् वाल्मीकि शब्दः इकारान्तः पुल्लिङ्गः वर्तते। यथा इकारान्तः पुल्लिङ्गः हरिशब्दः वर्तते, तथैव वाल्मीकि शब्दस्यापि रूपाणि भविष्यन्ति।
वाल्मीकिः पुल्लिङ्गे वल्मीके भवः भृगुवंशीय मुनिविशेषः इति त्रिकाण्डशेषः। यथा रावणान्तकरो राजा रघूणां वंशवर्धनः वाल्मीकिर्यस्य चरितं चक्रे भार्गवसत्तमः। पद्यमिदं मत्स्यपुराणे समुपलभ्यते 12 अर्थविस्तारस्य आवश्यकता नास्ति। सरलं पद्यमिदं। काव्यादर्शस्य भूमिकायामपि कविर्दण्डिः एकं पद्यम् उट्टङ्कयति। जाते जगति वाल्मीकौ कविरित्यभिधाभवत् कवि इति ततो व्यासे कवयस्त्वयि दण्डिनी इति। वाल्मीकिः इति एकं नामाभिधानं वर्तते। पूर्वं तस्य मूलं नाम आसीत् रत्नाकरः, तदपि अस्माभिः ज्ञातं। किन्तु वाल्मीकि इत्यस्य अनेके समानार्थकाः शब्दाः सन्ति। यथा प्राचेतस्, आदिकविः, मैत्रावरुणि, वाल्मीकिः इत्यादि शब्दाः वाल्मीकि इत्यस्य कृते प्रयुज्यन्ते। रामस्यायनं चरित्रमधिकृत्य कृतो ग्रन्थोऽयं श्रीरामचरितप्रतिपादको ग्रन्थः। वाल्मीकि कृते महाकाव्यभेदे तच्च सप्तकाण्डात्मकं, ब्रह्मलोके कोटिश्लोकात्मकं, मानुषे लोके च 24,000 500 आदिकाव्यं रामायणमिति। अनेन स्पष्टं भवति यत् ब्रह्मलोके एतस्य ग्रन्थस्य श्लोकसंख्या आसीत् कोटिपरिमिता। किन्तु भूमौ वाल्मीकिमुनिना यदा अयं ग्रन्थः रामचरिताख्यः ग्रन्थः रचितः, तस्मिन् ग्रन्थे 24,000 परिमिताः श्लोकाः सन्ति, पुनश्च तत्र 500 सर्गाः सन्ति। एतदपि एकम् अवधेयम्। इदानीं प्रश्नः भवति यत् वाल्मीकिमहर्षेः समयः कः? तर्हि तदर्थं केषाञ्चित् ग्रन्थानां समाश्रयेण एतद् अवगन्तुं शक्यते यत् यद्यपि वाल्मीकिसमय इदन्तया निर्णेतुम् उपकरणसौलभ्याभावान् न सुकरं, तथापि अन्तर्बहिरुभयविध साक्ष्यमाश्रित्य यत्किञ्चित् निश्चेतुं सुशकं तदिह समासेन प्रस्तूयते। जैन बौद्ध साहित्य ग्रन्थेषु अपि वाल्मीकिमहर्षेः रामस्य च उल्लेखः प्राप्यते इति कृत्वा ज्ञानं भवति यत् अयं प्राचीनः, ततः अपि प्राचीनः, तादृशः अयं ग्रन्थः, अयं कविः इति अस्माभिः अवगन्तव्यम्। जैनकवि विमलसूरिणा किल रामचरितं प्राकृतभाषायां निबद्धे पौमचर्या नाम्ना समुपवर्णितं वर्तते। एतत् काव्यरचनायाः कालः प्रायशः क्रैस्त 2षष्टितमोऽब्दे सम्भाव्यते। एवमेव बौद्धकविनाश्वघोषेणापि स्वकीये बुद्धचरिते सुन्दरकाण्डस्य रमणीयवर्णनस्य उल्लेखः उत्प्रेक्षानिचयस्य च संकलनं कृतं वर्तते। अतः बौद्धजैनसाहित्ययोः आश्रयं कृत्वा एतद् अवगन्तुं शक्यते यत् वाल्मीकिः आदिकविः, रामायणं च आदिकाव्यम्। संक्षेपेण रामायणकालः, वाल्मीकेः कालः क्रैस्तात् 500 वर्ष प्रागेव वर्तते इति अस्माभिः अवगन्तव्यम्। कुत्रचित् ग्रन्थे रामायणविषये, आदिकवि वाल्मीकिविषये च तादृशमपि प्राप्यते यत् वैवस्वतमन्वन्तरस्य प्रथमः कविः, अतः आदिकविरिति नाम्ना सम्बोध्यन्ते सर्वैरपि अन्यैः कविभिः। अनेन प्रकारेण वाल्मीकिः आदिकवि इति सिद्धं न भवति, किन्तु तथापि अग्रे अन्येषां ग्रन्थानां कवीनां मतं गृहीत्वा अस्माभिः एतद् निर्णेतुं शक्यते।
वाल्मीकि गीत रघुपुंगव गीत कीर्तै तृप्तिं करोमि कथमप्यधुना बुधाना। महाराज भोजः पंक्तिरियम् उट्टङ्कयति। वाल्मीकि गीति रघुपुंगव कीर्ति लेशैस्तृप्तिं करोमि कथमप्यधुना बुधानामिति। रामायणं नाम लौकिक साहित्यस्य अलौकिक कविना चरित्रेण च आरम्भः। अनुष्टुप् बहुलैर् विविधैश्छन्दोभिः 24,000 श्लोकैः गुम्फितं 500 सर्गात्मकं च काव्यं वर्तते। वाल्मीकि मुनिना प्रणीते रामायणे बालकांडे 4थे सर्गे 2 श्लोके पद्यमेकं प्राप्यते। तच्च यथा 24,000 श्लोकानाम् उक्तवान् ऋषिः तथा सर्गशतान् पञ्च षट्काण्डानि तथोत्तरम्। यत्र 24,000 परिमिताः श्लोकाः सन्ति, 500 सर्गाः सन्ति, तथा च 7 काण्डानि सन्ति। काण्डानामपि अस्माभिः ग्रन्थपरिचयस्य समये अस्माभिः तदपि अवधेयमेव अस्ति। किन्तु ऋषीणां मुनीनाम् इदमपि एकं मतं वर्तते यत् गायत्री मन्त्रे 24 अक्षराणि सन्ति इति कृत्वा गायत्री मन्त्रस्य भाष्यमिदं वर्तते रामायणाख्यं रामचरितं यद् वाल्मीकि मुनिना प्रणीतम्। अतः छात्रैः एतदपि अवगन्तव्यं यत् प्रत्येकम् अक्षरमादाय वाल्मीकि मुनिना 1,000 परिमिताः श्लोकाः रचिताः। गायत्री मन्त्रस्य माहात्म्यं तु प्रायः सर्वे जानन्ति, बहु प्रसिद्धः अयं मन्त्रः। किन्तु ऋषीणाम् इदमपि एकं मतं वर्तते यत् वाल्मीकि रामायणे गायत्री मन्त्रस्य विस्तारः अस्ति। तेन सिद्धं भवति यत् गायत्री मन्त्रादपि वाल्मीकि रामायणस्य अधिकं महत्त्वं वर्तते। किमर्थम् इति चेत् मन्त्रे सर्वेषाम् अधिकारः नास्ति, किन्तु वाल्मीकि रामायणे कथाश्रवणे वाल्मीकि रामायण इति ग्रन्थपठने ग्रन्थश्रवणे सर्वेषाम् अधिकारः वर्तते। पुनश्च गायत्री मन्त्रस्य एव विस्तारः अस्ति। पुनश्च कैश्चित् संशोधकैः तथापि संशोधितं वर्तते यत् सहस्र श्लोकान्ते गायत्री मन्त्रस्य यदक्षरम् आगच्छति तदक्षरेणैव अग्रिमप्रकरणस्य प्रारम्भः भवति इति संशोधितं वर्तते। तस्मिन् विषये अहम् अधिकस्पष्टतया वक्तुं न शक्नोमि। प्रकृतिवर्णने दक्षः निपुणः प्रवीणः अयं वाल्मीकिः कविः वर्तते। वाल्मीकि रामायणं नाम संस्कृतसाहित्यस्य अरुणोदयः सञ्जातः अनेन रामायणग्रन्थेन। कवीन्दुं नौमि वाल्मीकिं यस्य रामायणीं कथा चन्द्रिकामिव चिन्वन्ति चकोर इव साधवः। रामायणं नाम विश्वविख्यातं महाकाव्यं। तथा च वाल्मीकिना आदिकविना प्रणीतं काव्यमिदं महाकाव्यमिदं च वर्तते। सवः पुनातु वाल्मीकेः सूक्तामृतमहोदधिः ओङ्कारैव वर्णानां कवीनां प्रथमो मुनिः। क्षेमेन्द्रस्य पद्यमिदं वर्तते रामायणमञ्जर्यां च समुपलभ्यते। रामायणमञ्जरी इत्याख्यः ग्रन्थः आचार्य क्षेमेन्द्रस्य वर्तते। तत्र कथयति यथा वर्णानाम् आदिवर्णः ओङ्कारः वर्तते तथैव ग्रन्थानाम् आदिग्रन्थः रामायणाख्यः ग्रन्थः वर्तते। यथा वर्णानाम् आदिवर्णः ओङ्कारः वर्तते तथैव कवीनाम् आदिकविः वाल्मीकिः वर्तते। अतः एतदपि अस्माभिः अवगन्तव्यं भवति। ततो अग्रे एकं तदपि आगच्छति यत् आदिकविः नाम वाल्मीकिः। किन्तु आदिकवि वाल्मीकिस्तु भवति, किन्तु ब्रह्मणा प्रेरणा प्रदत्ता
ततश्च वाल्मीकिना अयं ग्रन्थः रचितः, अतः आदिकविरूपेण ब्रह्मा वर्तते इत्यपि अस्माभिः श्रीमद्भागवत महापुराणस्य प्रथमस्कन्धस्य प्रथमाध्यायस्य प्रथमं पद्यं स्मृत्वा अवगम्यते। तेने ब्रह्मरुदाय आदिकवये। अत्र आदिकवि इति श्रीमद्भागवत महापुराणस्य उपरि यावत्यः टीकाः समुपलभ्यन्ते तासु सर्वासु टीकासु आदिकवि इत्यस्य अर्थग्रहणे टीकाकाराः ब्रह्मणः एव उल्लेखं कुर्वन्ति। अतः आदिकविः नाम ब्रह्मा। ब्रह्मणः प्रेरणया अनेन वाल्मीकिना अयं ग्रन्थः प्रणीतः। आदिकाव्यमिदं चार्षं पुरा वाल्मीकिना कृतं, तदपि अत्र प्रसिद्धं वर्तते। ऋषे आद्यः कविरस्मि नाम्ना यादन्यत्र नूतनश्छन्दसाम् अवतारः। उत्तरे रामचरिते भवभूतिः द्वितीये अंके इदं लिखति। महर्षि वाल्मीकिना अयं ग्रन्थः तमसा नद्याः तटे विरचितः, तदपि सम्प्राप्यते। कीदृशः पूर्वप्रसङ्गः तस्मिन् विषयेपि भवन्तः प्रायः जानन्त्येव। मध्याह्नकालः वर्तते। महर्षि वाल्मीकेः एकः शिष्येषु एकः अन्तेवासी भूतः निकटवर्ती शिष्यः भरद्वाजः वर्तते। भरद्वाजेन सह ऋषिः मध्याह्नसन्ध्यां कर्तुं नदीतटं गच्छति। तत्र स्नानात् पूर्वं सन्ध्यायाः पूर्वं प्रकृतिनिरीक्षणं करोति। तस्मिन् अवसरे एका घटना भवति। सा प्रथिता प्रसिद्धा च घटना वर्तते। कश्चिदेकः निषादः तत्रैव वने रागकर्मणि प्रवृत्तस्य क्रौञ्चयुगलस्य अनुसन्धानं कृत्वा बाणप्रक्षेपं करोति। तत्र युगले क्रौञ्चस्य नाम नरक्रौञ्चस्य वधः भवति। ततश्च या क्रौञ्ची वर्तते सा अपि बहु दुःखिता पीडिता च भवति। आक्रन्दं कृत्वा स्वप्राणान् विसृजति सा क्रौञ्ची। प्रसिद्धं पद्यं मा निषाद प्रतिष्ठां त्वमगमः शाश्वतीः समाः यत्क्रौञ्च मिथुनादेकमवधीः काममोहितम् इति वाल्मीकि मुखात् घटनाम् इमां दृष्ट्वा सपदि सहसा मुखात् निस्सरितं पद्यमिदं वर्तते। इदं पद्यम् आदिमं पद्यं वर्तते, प्रथमं काव्यं वर्तते। अतः सर्वैः छात्रैः भारतीयैः एतस्य पद्यस्य आश्रयः करणीयः। अस्मिन् पद्येपि एका विस्तृता कथा वर्तते, किन्तु समयाभावात् अस्माभिः तद् न इदानीं कथ्यते। किन्तु संक्षेपेण कालान्तरे पुनश्च अस्मिन् विषये यदा अस्माकं समागमः भविष्यति, विद्याव्यासङ्गः भविष्यति, तस्मिन् अवसरे कथयिष्ये यत् अस्मिन्नेव पद्ये महर्षि वाल्मीकिः न केवलं निषादं लक्ष्यीकृत्य श्रापवचांसि वदति, अपितु अस्मिन्नेव पद्ये समग्रस्य रामायणस्य निदर्शनमपि पूर्वभूमिकारूपेण अत्र भवति। तदपि अस्माभिः अवगन्तव्यमस्ति। केन शब्देन रामायणस्य किं काण्डं वा कः काण्डः इत्यपि अवगन्तुं शक्यते, किन्तु समयाभावात् इदानीम् अहं तत्र न गच्छामि। निषादविद्धाण्डजदर्शनोत्थः श्लोकत्वमापद्यत यस्य शोकः। रघुवंश महाकाव्ये 14 सर्गे 70तमोऽयं श्लोकः वर्तते। यथा अयम् आदिकविः तथैव संस्कृतभाषायां कविकुलगुरुः कालिदासः वर्तते, प्रथितः प्रसिद्धः कविः।
सोऽपि कविः स्व रघुवंश महाकाव्ये इदं पद्यं लिखति। ततश्च काव्यस्यात्मा स एवार्थस्तथा चादिकवेः पुरा क्रौञ्चद्वन्द्ववियोगार्थः शोकः श्लोकत्वमागतः। ध्वन्यालोके आनन्दवर्धनाचार्यः अपि वाल्मीकिमहर्षेः अयमेव शोकः श्लोकत्वं गतः प्राप्तः तस्य अनेन पद्येन प्रथमोद्योते पंचमोऽयं श्लोकः वर्तते। माधुर्यमोज प्रसाद गुणसमन्वितं प्राञ्जलं भावपूर्णं मनोहरं पदलालित्यं रसपूर्णम् आदिकाव्यं भारतीय संस्कृति दर्शनम् आचार संहितायाः सभ्यतायाः सुस्पष्टं चित्रं चरित्रं नीतिशिक्षायाः संग्रहः वेदोपवेदानां निष्कर्षः छन्दसाम् आयुर्वेद संगीतादि विद्यानां नवरसरुचिरतया कृतिरियं प्रथिता प्रसिद्धा च वर्तते तदपि अस्माभिः अवगन्तव्यं भवति। अस्य महाकाव्यस्य भाषा प्राञ्जला तथा च ललितमधुरा प्रसादगुणगुम्फिता भावानां भव्यता छन्दसाम् औचित्यं रसानां सरसपरिपाकः अलङ्काराणाम् आभरणं नूनं परिपूर्णतामवगाहते। मानवीयान्तः प्रकृतेः सालङ्कारं निरूपणं नैसर्गिकं विश्लेषणं बाह्यप्राकृतिकदृश्यानां सजीवचित्रणं गिरिनिर्झरसरिता वन्यलता द्रुमकुसुम षड्ऋतु प्रभृतिवर्णनं च यादृशमत्र समपद्यत न तादृशमन्यत्र सुलभम्। प्रकृतिवर्णनं छन्दसाम् औचित्यं तथा च प्रकृतेः नैसर्गिकं विश्लेषणं यदत्र गिरिनिर्झरसरितां वन्यलता द्रुमकुसुम ऋतूनां यादृशं वर्णनमत्र लभ्यते अस्माभिः तादृशं न कुत्रापि अवलोकितं वा इदानीम् अन्यत्र एतादृशं वर्णनं यत्र यत्र दृश्यते तत्र तत्र वाल्मीकेः प्रभावः तत्प्रणीतग्रन्थस्य प्रभावश्च निश्चिततया दृश्यते एव। रामायणम् इति यत् पदं वर्तते यः शब्दः वर्तते तस्य कोऽर्थः इति प्रश्ने जाते सति रामस्य अयणं रामस्य इति अकारान्तः पुल्लिङ्ग रामशब्दस्य षष्ठी एकवचनं सिद्धं स्पष्टं किन्तु ततोऽग्रे अयणम् इत्यस्य कोऽर्थः इति प्रश्ने जाते सति अयणम् इत्यस्य पञ्च अर्थाः भवन्ति तद् विशेषतया अस्माभिः अवगन्तव्यम्। अयणम् इत्यस्य शब्दस्य कोऽर्थः रामस्य अयनं वा अत्र अयणं नाम मार्गः रामस्य मार्गः अयणं नाम भक्तिः रामस्य भक्तिः अयणं नाम सेवा नाम रामस्य सेवा अयणं नाम शास्त्रं नाम रामस्य शास्त्रम् अयनं वा अयणं नाम चरित्रं रामस्य चरित्रम् इति रामायणम्। अतः रामायण शब्दस्य अयम् अर्थः भवति आदिमं काव्यं वर्तते महाकाव्यं वर्तते महाकाव्यस्य यद् लक्षणमस्ति तद् लक्षणमपि अत्र पूर्णतया अस्माभिः अवलोक्यते। सर्गबन्धो महाकाव्यं तत्रैको नायकः सुरः सद्वंशक्षत्रियो वापि धीरोदात्तगुणान्वितः इति महाकाव्यस्य यद् लक्षणमस्ति तदत्र घटितं भवति। अतः रामायण इति शब्दस्य अर्थानुसन्धाने अस्माभिः एतद् ज्ञेयं रामायणे रामेण यः मार्गः दर्शितः रामस्य येन सेवा कृता रामेण यस्य सेवा कृता यादृशी सेवा कृता रामस्य भक्तिः रामस्य शास्त्रं रामस्य चरितम् एतत् सर्वं मनसि निधाय अस्माभिः एतस्य महाकाव्यस्य अनुसन्धानं कर्तव्यम्। रामायणे बालकाण्डे चतुर्थे सर्गे नवमे पद्ये एतदपि प्राप्यते यत् हास्यशृङ्गार कारुण्य रौद्रवीर भयानकैः
बीभत्साद्भुत संयुक्तं काव्यमेतद् गायताम् नाम अस्मिन् महाकाव्ये आदिकाव्ये सर्वेषां रसानामपि समवायः वर्तते, किन्तु करुणरसात् एतस्य पद्यस्य आदिपद्यस्य काव्यस्य वाल्मीकिमुखात् निःसृतस्य वचनस्य कारुण्यं तत्र प्रतीयते। मा निषाद प्रतिष्ठात्वमगमः शाश्वतिः समाः इत्यत्र कारुण्यं दृश्यते। अतः रामायणस्य मुख्यरसः करुणः इत्यपि ऋषीणां मुनीनां कवीनां मतं वर्तते। कवि भवभूतिः अपि कथयति वा भवभूतेः अपि स्वविरचिते उत्तररामचरिते प्रधानरसः करुणः एतदर्थम् अस्माभिः श्रूयते यत् एको रसः करुण एव निमित्त भेदात् भिन्न पृथक् पृथगिवाश्रयते विवर्तान् आवर्त बुद्बुद तरंगमयान् विकारान् अम्भो यथा सलिलमेव तु तत्समग्र। कारुण्यं भवभूतेः एको रसः करुण एव। तथा च कवि भवभूतिः अपि रामचरितम् आश्रित्य एव उत्तररामचरितं लिखति, अतः तत्रापि प्रधानरसः करुणः एव। अतः अत्र रामायणे प्रायः सर्वेपि रसाः सन्ति, किन्तु प्रधानतया करुणरसः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् इत्यपि प्रसिद्धं पद्यं वर्तते। बृहद्धर्मपुराणे स्कान्दपुराणे रामायणस्य माहात्म्यं गीयते। तच्च यथा पठ रामायणं व्यासं काव्यबीजं सनातनं यत्र रामचरित्रं स्यात् तदहं तत्र शक्तिमान् बृहद्धर्मपुराणस्य पद्यमिदं वर्तते। रामायणं नाम परं तु काव्यं पुण्यप्रदं वै शृणुतद्विजेन्द्राः। किं रामायणं नाम परं तु काव्यं पुण्यप्रदं वै शृणुतद्विजेन्द्राः यस्मिन् श्रुते जन्म जरादिनाशो भवत्यदोषः स नरोच्युतः स्यात्। स्कंदपुराणे पद्यमिदं समुपलभ्यते। वाल्मीकि गिरिसम्भूता रामाम्भो निधि संगता श्रीमद् रामायणी गंगा पुनाति भुवनत्रयम्। वाल्मीकि मुनिना प्रणीतं महाकाव्यमिदं भुवनत्रयं पुनाति, त्रिभुवनं पुनाति। अतः एतदपि मनसि अवधारणीयम्। नलचम्पू इत्याख्ये ग्रन्थे अपि एकं पद्यं प्रसिद्धं पद्यम् अस्माभिः प्राप्यते। सदूषणापि निर्दोषा सखरापि सुकोमला नमस्तस्मै कृतायेन रम्या रामायणी कथा। अत्र सदूषणापि निर्दोषा सखरापि सुकोमला इत्यत्र श्लेषः। नाम खरदूषण इत्याख्यौ द्वौ असुरौ आस्तां रामायण काले। भगवता रामेण ययोर्वधः कृतः। अतः सदूषणानि दूषण सहिता तथापि निर्दोषा, खरेण सहिता नाम खरासुरेण सहिता तथापि सखरापि सुकोमल, तथापि खर राक्षसयुता किन्तु तथापि सुकोमल, दूषण राक्षसयुता तथापि निर्दोषा। का तर्हि इयं रम्या रामायणी कथा एतदपि अस्माभिः अवगन्तव्यं। बहु प्रथितं प्रसिद्धं पद्यं। रामायणम् इति अस्माकं संस्कृतसाहित्यस्य इतिहासभूतः ग्रन्थः इति अपि अवगन्तुं ज्ञातुं कथयितुं शक्यते। यथा दर्शनशास्त्रं वर्तते, व्याकरणशास्त्रं वर्तते, साहित्यशास्त्रं वर्तते, पुराणशास्त्रं वर्तते, ज्योतिषशास्त्रं वर्तते, किन्तु अत्र पुराणे इतिहास इति विषये अस्माभिः प्रायः रामायण महाभारतयोः गणना क्रियते। अतः रामायण महाभारते इतिहास ग्रन्थौ इमौ। अतः इतिहासस्य किं लक्षणम् इति
विष्णुधर्मोत्तर पुराणे इतिहासस्य लक्षणं दीयते। धर्मार्थ काम मोक्षाणाम् उपदेश समन्वितं पूर्ववृत्तं कथायुक्तम् इतिहासं प्रचक्षते। एतत् कथ्यते इति ह आस एवं प्रकारेण एव आसीत् इति इतिहास ग्रन्थस्य अर्थः, इतिहास शब्दस्य अर्थः भवति। पुनश्च रामायणम् एवं प्रकारेण एव रामचरितम् आसीत्, श्री रामचन्द्रस्य कालः आसीत् इत्यपि अस्माभिः अवगन्तव्यं। कारणं तपः तप्त्वा ऋषिणा मुनिना वाल्मीकिना अयं ग्रन्थः लिखितः, अतः तत्र मिथ्या किमपि नास्ति। यादृशं वातावरणं, यादृशी समाजव्यवस्था, यादृशी स्थितिः, यादृशी परिस्थितिः, यादृशं रामचन्द्रस्य कार्यम् आसीत् तादृशमेव सुसंगतितया अत्र वाल्मीकिमुनिना लिखितं प्रणीतं वर्तते। यथा वाल्मीकि रामायणं वर्तते तथैव अन्येपि रामायणग्रन्थाः सन्ति। तत्र अद्भुतरामायणम्, अध्यात्मरामायणं, काकभुषुण्डिरामायणं, योगवासिष्ठ्यरामायणम्, आनन्दरामायणं, कृत्तिवासरामायणं, रामचरितमानसं यत् तुलसीदास विरचितं वर्तते तत्रापि रामचरितं वर्तते, किन्तु रामचरितं सुरगिरायां संस्कृतभाषायां नास्ति, किन्तु तत्रापि रामचरितं वर्तते इति कृत्वा तस्यापि उल्लेखः। पुनश्च अग्रे श्रीमद् वाल्मीकीय रामायणे अपि बह्व्यः टीकाः सन्ति। तासां टीकानाम् अस्माभिः स्थालिपुलाकन्यायेन काश्चन टीकाः इमाः सन्ति। कतकटीका, तिलकटीका, रामाभिरामी व्याख्या, भूषणटीका गोविन्दराजस्य, रामायण शिरोमणि शिवसहायस्य, तीर्थव्याख्या माहेश्वरतीर्थस्य, तत्त्वदीप नाम्ना एका टीका वर्तते, विवेकतिलक, रामायणकूट, रामायण विरोध परिहार, रामायण सेतु, तात्पर्य तरणि, रामायण सप्तबिंब, वाल्मीकि हृदय, रामायण तात्पर्य निर्णय, रामायण भूषण, रामायण सारदीपिका, विद्वन् मनोरंजिनी, कल्पवल्लिका, रामायणार्थ प्रकाशिका, बह्व्यः टीकाः एतादृश्यः सन्ति। प्रायः सर्वासु भारतीय भाषासु टीकाः समुपलभ्यन्ते। इदानीम् एकं महत्वपूर्णम् एतदपि अस्माभिः अवगन्तव्यं यत् वाल्मीकि रामायणे प्रारम्भे वाल्मीकि मुनिना मंगलाचरणं नाचरितम्, किन्तु यः श्लोकः लिखितः प्रथमः श्लोकः ओम तपः स्वाध्याय निरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। अत्र तपः अयं शब्दः तपः तप्त्वा एव ब्रह्मणा तपः आचरितं, पुनः भगवता नारायणेन चतुश्लोकी भागवतस्य उपदेशः सम्प्राप्तः, तथैव वाल्मीकि मुनिनापि तपः तप्त्वा एव अस्य ग्रन्थस्य रचना कृता वर्तते। अतः तपः बहु महत्वपूर्णः। अतः छात्रैः अपि स्वजीवने तपः कृत्वा स्वाध्यायं कर्तव्यम्। अथवा एतदपि कथयितुं शक्यते यत् छात्राः प्रतिदिनं स्वाध्यायं कुर्वन्ति, तत् स्वाध्याय कर्म अपि छात्राणां तपः। अतः अस्माकं गुरवः अपि समये समये तथा कथयन्ति स्म यत् छात्राणाम् अध्ययनं तपः। निष्ठापूर्वकं प्रामाणिकतया छात्रैः विद्यार्थी अवस्थायां ब्रह्मचर्याश्रमे छात्रालये उषित्वा स्थित्वा तपः क्रियते वा स्वाध्यायः क्रियते चेत् तस्य छात्रस्य तत् तपः एव अस्ति। एवं एतदपि एकं कथ्यते यत्
प्रथमे श्लोके तपः शब्दः एतदर्थं स्थापितः कारणं रामायणे येषां येषां चर्चा तत्र भवता वाल्मीकिमुनिना कृता वर्तते तत्र तत्र तैः तैः समये समये तपः आचरितं वर्तते। ब्रह्मा भवतु, वाल्मीकिः वा भवतु, विश्वामित्रः भवतु, भगीरथो वा भवतु, भृगुः वा भवतु, एतेषां सर्वेषां तपश्चर्या विषये श्रीमद् वाल्मीकीय रामायणे आगच्छत्येव। अतः एव तपः इति शब्देन अस्य ग्रन्थस्य प्रारम्भः कृतः वर्तते। इदानीम् अस्य ग्रन्थस्य अस्माभिः संक्षेपेण परिचयः क्रियते। वाल्मीकीय रामायणे आदौ माहात्म्यम् आगच्छति। माहात्म्ये 5 अध्यायाः सन्ति, किन्तु एतद् माहात्म्यं भगवता वेदव्यासेन प्रणीते स्कन्दपुराणे प्राप्यते। तत्र कलियुगस्थितिः, कलिकालात् उद्धारोपायाः, रामायणमहिमा, नारद सनत्कुमार संवादः, रामायण कथया उद्धारः, माघमासे रामायण श्रवण फलकथनं, चैत्रमासे रामायण पठनस्य श्रवणस्य फलं, माहात्म्यं, रामायणस्य नवान्न पारायण विधिः इत्यादि विषयाः माहात्म्ये वर्णिताः सन्ति। प्रारम्भे अस्माभिः मङ्गलाचरणे यः श्लोकः उक्तः श्रीराम शरणं समस्त जगताम्, इदं पद्यमपि तत्रैव लभ्यते। इदानीं छात्राणाम् अग्रिम विद्याभ्यासाय एतद् कथ्यते। संसारे समाजे बहुविधाः रामायण ग्रन्थाः समुपलभ्यन्ते, किन्तु अत्र एतदेकम् अवधारणीयं यत् महाराजा सयाजीराव विश्वविद्यालय वटपत्तनतः रामायणस्य या समीक्षिता वृत्तिः प्रकाशिता वर्तते सा एव प्रमाणभूता वर्तते इत्यपि एकं विदुषां मतं वर्तते। अतः रामायणः ग्रन्थः ग्राह्यः चेत् महाराजा सयाजीराव विश्वविद्यालयात् प्रकाशितः समीक्षिता वृत्तिरूपेण प्रकाशितः ग्रन्थः एव अस्माभिः विशेषतो अध्ययनाय ग्राह्यः। तथैव महाभारताख्यः ग्रन्थः भाण्डारकर इंस्टिट्यूट ऑफ पुणे महाभारतस्य समीक्षिता वृत्तिः ततः प्रकाशिता वर्तते। अतः महाभारतस्य अन्यानि अपि प्रकाशित पुस्तकानि अन्येपि प्रकाशिताः ग्रन्थाः लभ्यन्ते, किन्तु अस्माभिः अत्र पुणे संस्थानस्य एव ग्रन्थः ग्राह्यः। तथैव भागवत महापुराणस्य विषये अपि तथा लभ्यते यत् भोजे विद्याभवनं कर्णावती भागवतस्य समीक्षिता वृत्ति तैः प्रकाशिता वर्तते। अतः भागवत ग्रन्थः ततः ग्राह्यः। बालकाण्डः, तत्र 77 सर्गाः सन्ति। बहु संक्षेपेण इदानीम् अस्माभिः 5 वा 10 निमेषेषु एतत् समाप्यते। बालकाण्डः नारदमुखात् वाल्मीकिं प्रति संक्षेपेण श्रीरामचरितम्। वाल्मीकिः ब्रह्मणः मुखात् आदेशं प्राप्नोति, संक्षेपेण रामचरितमपि शृणोति प्राप्नोति। पुनश्च श्रीनारदः अपि तत्रागत्य महर्षिं वाल्मीकिं लक्ष्यीकृत्य श्रीरामचरितं संक्षेपेण कथयति। देवर्षि नारदः अस्माकं शास्त्राणां प्रवर्तकः इत्यपि वक्तुम् अतिशयोक्तिः नास्ति। कारणं वेदव्यासस्य मार्गदर्शकः ग्रंथ प्रणयने मार्गदर्शनं करोति देवर्षि नारदः। तथैव महर्षि वाल्मीकेः आश्रमं गत्वा अपि रामायण ग्रन्थस्य रचनायै देवर्षि नारदः एव प्रेरणां ददाति। अतः देवर्षि नारदस्य प्रेरणया एव अस्माभिः महाभारतं, पुराणानि, वाल्मीकि रामायणम् इत्यादि ग्रन्थाः सम्प्राप्ताः इत्यत्र नारदस्य, देवर्षि नारदस्य बहु मूल्यपूर्णं योगदानं, मूल्यपूर्णा च प्रेरणा वर्तते। एतदपि अस्माभिः अवगन्तव्यं। गुरुणाम् एतदेव कार्यं वर्तते यत् समये समये यत्र यत्र यस्य यस्य छात्रस्य कृते प्रेरणा आवश्यकी वर्तते तस्मै तस्मै छात्राय प्रेरणा देया भवति। तया प्रेरणया अग्रे गत्वा किं भविष्यति तद् अनेन स्पष्टं भवति। यद् नारदस्य प्रेरणया अस्माभिः किं प्राप्तम्, अतः इदानीं काले अपि गुरुभिः प्रेरणा दीयते। तया प्रेरणया छात्राः अग्रे गत्वा कीदृशान् ग्रन्थान्
रचयिष्यन्ति तथा च भारतीय संस्कृतेः निर्वहणं करिष्यन्ति तत्तु कालः एव जानाति। किन्तु क्रौञ्चवधः, शोकात् श्लोकः इत्यादिकं सर्वं चरित्रं बालकाण्डे आगच्छति। संक्षेपरामायणं वाल्मीकिमुनिना आदौ श्रुतम्। अस्माभिः अपि एकेन पद्येन समग्रमपि रामायणस्य वृत्तम् अवगम्यते। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं प्रसिद्धं पद्यं। श्रीरामकरुणामृत इत्याख्ये ग्रन्थे इदं पद्यं लभ्यते। पुनश्च संक्षेपेणैव तत्र अत्र सप्तकाण्डानि भविष्यन्ति, 24 परिमिता सहस्रपरिमिताः श्लोकाः भविष्यन्ति, 500 सर्गाः भविष्यन्ति। एतत् सर्वं पुनश्च लवकुशयोर्मुखात् रामायणश्रवणम्। अग्रे गत्वा दशरथेन सुरक्षिता अयोध्यानगरी, तत्कालीना उत्तमा स्थितिः, तस्याः वर्णनं बालकाण्डे वर्तते। बालकाण्डस्य प्रारम्भः यथा भवति प्रेरणया देवर्षि नारदस्य, तथैव बालकाण्डस्य परिसमाप्तिः भवति दशरथपुत्राणां विवाहगाथा तथा च भरतशत्रुघ्नयोः मातुलगृहे प्रस्थानम् इति कथानकं यावत्। अतः शास्त्रविद्याग्रहणं, शस्त्रविद्याग्रहणं, वसिष्ठऋषेः सकाशात् शास्त्रग्रहणं, विश्वामित्र ऋषेः सकाशात् शस्त्रविद्याग्रहणं, ताटकावधः, ऋषीणां यज्ञरक्षा, मिथिलाप्रस्थानं, तथा च अहल्या उद्धारः, वसिष्ठविश्वामित्रसंवादः, कामधेनुग्रहणविषये बहु महत्वपूर्णः अयं संवादः वर्तते। जनकेन विश्वामित्ररामलक्ष्मणानां सत्कारः, धनुर्भङ्गः, सीतास्वयंवरः, रामलक्ष्मणयोः मेलनं, रामलक्ष्मणयोः विवाहः, भरतशत्रुघ्नयोः विवाहः, कुशध्वजकन्ययोः कन्याभ्यां सह भरतशत्रुघ्नयोः विवाहः भवति इत्यादिकं सर्वं वृत्तं। चतुर्णां भ्रातॄणां विवाहप्रसङ्गः बालकाण्डे आगच्छति। एतत् सर्वं कथानकं बालकाण्डे वर्तते। द्वितीयः काण्डः वर्तते वा द्वितीयं काण्डं वर्तते अयोध्याकाण्डः। अत्र 19 परिमिताः सर्गाः सन्ति, अर्थात् 119 सर्गाः अत्र सन्ति। अयोध्या, मथुरा, माया, काशी, काञ्ची, अवन्तिका, पुरी, द्वारवती चैव सप्तैका मोक्षदायिका प्रसिद्धं पद्यं। तत्र आदिनगरी अयोध्यानगरी, न योध्या, यत्र युद्धमेव न भवति, युद्धस्य चर्चा एव न भवति, कलह एव न भवति, तादृशीयं नगरी इति कृत्वा तस्याः नगर्याः नामधेयं वर्तते अयोध्या। श्रीरामस्य सद्गुणानां वर्णनेन अस्य काण्डस्य प्रारम्भः भवति। दशरथस्य रामराज्याभिषेकस्य विचारः क्रियते। कैकेयी वचनं, रामस्य वनवाससज्जता, आज्ञाग्रहणं, सीता अपि वनं गन्तुम् उद्युक्ता, लक्ष्मणोऽपि उद्युक्तः, नगरवासिनां स्थितिः, सुमित्रायाः लक्ष्मणाय उपदेशः दीयते। अयं महत्वपूर्णः प्रसङ्गः। लक्ष्मणः गच्छति मातरं प्रति आज्ञां नेतुं, यदहं भ्रात्रा सह वनं गन्तुम् इच्छामि, अहं जिगमिषुः अस्मि, यद् भ्रात्रा सह मम गमनं भवेत्, अहं वनं गच्छामि 14 वर्षं यावत्। तदा सुमित्रा एकं पद्यं वदति। बहु न्यूनं वदति सुमित्रा, किन्तु महत्वपूर्णं पद्यं वदति अत्र। किं च तत् पद्यं? रामं दशरथं विद्धि मां विद्धि जनकात्मजा, जनकात्मजाम् अयोध्यामटवीं विद्धि गच्छ पुत्र यथा सुखम्। अतः एतदपि अत्र अवगन्तव्यम्। अयोध्यावासिनां रामगमनेन विलापः, गंगातटे विश्रामः, निषादराज गुहद्वारा सत्कारः, भरद्वाजाश्रमे गमनं, चित्रकूटमार्गदर्शनं, वास्तुशान्तिं कृत्वा रामस्य कुटीरप्रवेशः, श्रवणप्रसङ्गः अपरस्मिन् भागे दशरथेन उच्यते। दशरथस्य मृत्युः, मातुलगृहात् भरतशत्रुघ्नयोः आगमनं, तथा च भरतस्य रोषः मातरि, दशरथस्य अन्त्येष्टिसंस्कारः, मन्थरायां रोषः, भरतस्य रामं प्रति प्रस्थानं, गुहभरतयोः मेलनं, संवादश्च बहु महत्वपूर्णः।
भरतस्य भरद्वाजाश्रमे प्रवेशः, भरतस्य चित्रकूट यात्रा, श्रीरामस्य लक्ष्मणं प्रति भरताय शुभवचनानि, भरतमाहात्म्यं, श्रीराम भरत मेलनं, राजनीति ज्ञानं तत्र चित्रकूटेव उषित्वा श्रीरामः भरतं शिक्षयति, राजनीति ज्ञानं प्रयच्छति। श्रीरामस्य पित्रे जलाञ्जलिः, भरतस्य प्रायोपवेशनाग्रहः, पादुकाग्रहणं, श्रीरामस्य अत्रे मुनेः आश्रमं प्रति गमनं, सीतायै अनसूयोपदेशः, अनसूया सीतायै आभूषणानि वस्त्राणि च ददाति। अनेन कथानकेन अयोध्याकाण्डस्य परिसमाप्तिः भवति। तृतीयः काण्डः वा तृतीयं काण्डं वर्तते अरण्यकाण्डः। अत्र 75 सर्गाः सन्ति। वनगमनम् इति रामायणस्य आर्धतत्त्वं वर्तते। अनेन स्पष्टं भवति यत् रामः वनं गच्छति, वनं गतः रामः एव श्रीरामः भवति। छात्रैः एतदपि एकम् अवगन्तव्यम् अत्र अवसरे। राम वन गए, श्री राम बन गए। वकार बकारयोर्भेदः नास्ति इति अस्माभिः श्रूयते। यथा व्रज ब्रज, तथैव अत्र राम वनं गच्छति, राम वन गए। अत्र वकारस्य बकारः, राम बन गए, तो वो राम बन गए। श्री रामायणे अरण्यकाण्डः बहु महत्वपूर्णः। कारणं तेन अरण्यकाण्डेन एव श्रीरामचन्द्रस्य जीवनं कीदृक् महत्वपूर्णम् आसीत् तस्य बोधः भवति। पुनश्च अत्र काण्डेऽस्मिन् श्रीरामलक्ष्मणसीतानां विविधानां ऋषीणाम् आश्रमप्रवेशः, विराधवधः, सुतीक्ष्णाश्रमे गमनं, पञ्चाप्सरतीर्थवर्णनम्, अगस्त्याश्रम प्रभावः, पञ्चवट्यां निवासः, पर्णशाला निर्माणं, शूर्पणखा कर्णनासिका छेदनं, शूर्पणखायाः लक्ष्मणं प्रति प्रणययाचनं, खरदूषण त्रिशिरा वधः, सीताहरणं, मारीचस्य साहाय्येन सुवर्णमृग प्रसंगः, जटायुदर्शनं, श्रीरामस्य सीतायै विलापः, कबन्धस्यात्मकथा, ऋष्यमूकपर्वतस्य प्रसंगः, पंपा सरोवरस्य वर्णनं, मतंगमुनिः तथा च मतंगमुनेः शिष्यभूता शबरी। अनेन शबरी प्रसंगेन अरण्यकाण्डस्य परिसमाप्तिः भवति। ततश्च वर्तते किष्किन्धाकाण्डः वा चतुर्थं काण्डं किष्किन्धाकाण्ड। अत्र 67 सर्गाः सन्ति। पंपा सरोवर वर्णनात् प्रारम्भः भवति। श्रीराम हनुमतोः समागमः अस्मिन् काण्डे भवति इति कृत्वा महत्वपूर्णः। श्रीरामसुग्रीवयोः मैत्री, वालेर्वधः, सुग्रीवस्याभिषेकः, सीतान्वेषणाय सर्वासु दिक्षु वानराणां प्रस्थानं, जाम्बुवन् अंगद हनुमानादीनां दक्षिणदिशि प्रस्थानं, जाम्बुवन् द्वारा हनुमते तस्योत्पत्तिकथा, समुद्रलङ्घनाय हनुमतः उत्साहः। अयं बहु महत्वपूर्णः प्रसङ्गः वर्तते। अनेन प्रसङ्गेन किष्किन्धाकाण्डस्य परिसमाप्तिः भवति। पञ्चमः महत्वपूर्णः काण्डः वा महत्वपूर्णं काण्डं सुन्दरकाण्डम्। अत्र 68 सर्गाः सन्ति। सुन्दरे सुन्दरो रामः, सीता चैवात्र सुन्दरी, सुन्दरं हनुमत्कार्यं, सुन्दरे किं न सुन्दरम्। हनुमतः समुद्रलङ्घनं, मैनाकपर्वतः, सुरसा विजयः, सिंहिका वधः, लङ्कायां हनुमतः प्रवेशः, सीतान्वेषणं, पुष्पकविमानदर्शनम्, अशोकवाटिकायां प्रवेशः, तत्र सीतायाः दर्शनं, किष्किन्धायां स्वामी दर्शनं, सुंदरकांडे सेवाग्रहणं, सुंदरकांडे सीता दर्शनम्। अर्थात किष्किन्धाकाण्डस्य प्रारम्भे स्वामी सेवकयोः मेलनं भवति। अत्र सुंदरकांडे मातापुत्रयोः मेलनं भवति।
स्वामी सेवकयोः नाम राम हनुमतोः मेलनं किष्किन्धाकाण्डे। अस्य काण्डस्य नामधेयं वर्तते सुन्दरकाण्ड। कारणम् अत्र माता पुत्रयोः मेलनं भवति। सीता माता वर्तते, श्रीरामचन्द्रः स्वामीभूतः वर्तते हनुमतः, अतः अत्र सीतादर्शनं। स्वामिनः कार्यं मया साधितम् इति एकः हनुमतः मनसि यः सन्तोषः वर्तते, तेन कारणेन अस्य काण्डस्य नामधेयं वर्तते सुन्दरकाण्ड। अशोकवाटिकायां रावणः आगच्छति, त्रिजटायाः स्वप्नः, हनुमता सीताग्रे रामकथा श्राविता, चित्रकूटे वासप्रसङ्गः श्रावितः, चित्रकूटे स्थित्वा यः एकः महत्वपूर्णः वायसप्रसङ्गः वर्तते, काकप्रसङ्गः वर्तते, सः श्रावितः। मुद्रिकादानम्, अशोकवाटिका विध्वंसः, चैत्यप्रासाद विध्वंसः, बहूनां राक्षसानां हनुमता कृतः वधः। इन्द्रजित् हनुमतोः युद्धं, श्रीरामस्य दूतत्वेन हनुमतः परिचयः रावणसभायां, विभीषणेन दूताः अवध्याः इति सभायां विभीषणस्य कथनं, लङ्कादाहनं, चूडामणिं गृहीत्वा हनुमतः लङ्कायाः प्रस्थानं, मधुवनप्रसङ्गः, हनुमतः श्रीरामाग्रे सीतासन्देशकथनं, परस्परविलापवृत्तान्तम्, एतत् सर्वम् आगच्छति सुन्दरकाण्डे। षष्ठं काण्डं वर्तते युद्धकाण्ड। 28-100 सर्गाः अस्मिन् काण्डे सन्ति। श्रीरामेण कृता हनुमतः प्रशंसा अनेन प्रसङ्गेन अस्य काण्डस्य प्रारम्भः भवति। समुद्रे सेतुनिर्माणाय सुग्रीवस्योत्साहः, विभीषणस्य रावणाग्रे अनुनयः, विभीषणस्य रावणेन अपमानात् तिरस्कारः, विभीषणस्य निष्कासनं, श्रीरामस्य समुद्रतटे प्रायोपवेशनं, सेतुनिर्माणं नलनीलाभ्यां क्रियते। नैके प्रस्तावाः रामपक्षात् रावणं प्रति प्रेष्यन्ते। रामरावणयोर्युद्धः, युद्धकाण्डं नाम युद्ध। गगनं गगनाकारं सागरः सागरोपमः, रामरावणयोर्युद्धं रामरावणयोरिव। अर्थात् अनन्वय अलङ्कार भूतं युद्धमिदं रामरावणयोः। आदित्यहृदयस्तोत्रस्य प्राप्तिः रावणवधात् पूर्वं रामेण ऋषिद्वारा ऋषिणा वा क्रियते। रावणस्य वधः, कुम्भकर्णस्य वधः, पुष्पकविमानं गृहीत्वा प्रस्थानं कर्तव्यमस्ति अयोध्यां प्रति, तत्पूर्वं सीतायाः अग्निपरीक्षणं, ऋषीणां मित्राणां मेलनं कृत्वा अयोध्यां प्रति रामस्य प्रस्थानं, भरतमेलनं, रामराज्याभिषेकः, रामस्य नगरयात्रा, अस्य ग्रन्थस्य माहात्म्यम्। अनेन प्रकारेण युद्धकाण्डस्य परिसमाप्तिः भवति। सप्तमं काण्डं वर्तते उत्तरकाण्डम्। 11-100 सर्गाः अस्मिन् काण्डे सन्ति। पुनश्च अत्र एकः प्रक्षिप्तः सर्गः वर्तते। अन्यस्मिन्नपि एकस्मिन् काण्डे एकः प्रक्षिप्तः सर्गः आसीत्। श्रीरामराज्ये ऋषीणां मुनीनाम् आगमनं, रावणादि जन्मतपवरदानकथाः, सीतायाः लोकापवादः, स्नेहं दयां च सौख्यं च इति पद्यं यदुत्तररामचरिते वर्तते, तदनुसारं रामस्य सीतात्यागः, लोकरञ्जनाय वाल्मीकिमुनेः आश्रमे सीतायाः निवासः, रामलक्ष्मणसंवादः महत्वपूर्णः। कारणं लक्ष्मणः सीतां त्यक्तुं गच्छति। कीदृशी स्थितिः सीतायाः वर्तते, कीदृशी स्थितिः रामस्य वर्तते, एतस्य साक्षीभूतः एकः एव लक्ष्मणः आसीत्। स एव समग्रं वृत्तं जानाति स्म इति कृत्वा परस्परं संवादः क्रियते रामलक्ष्मणाभ्यां। नृपनेमिवसिष्ठशापकथा, ययाति शुक्राचार्यकथनं, श्रीरामेण कृतः अश्वमेधयज्ञः, लवकुशाभ्यां रामायणगानं, सीताशपथः, भूमौ रसातले सीतायाः प्रवेशः, पुत्रग्रहणं, श्रीरामस्य प्रस्थानम्। अनेन प्रकारेण उत्तरकाण्डस्यापि परिसमाप्तिः भवति। इत्थं रामायणचरितं
बहुभिः वर्षैः अपि गातुं न शक्यते, किन्तु अनेन प्रकारेण संक्षेपेण वाल्मीकिरामायणस्य परिचयः, वाल्मीकिमहर्षेः परिचयः प्रदीयते। तथा च अन्ते ब्रह्मणा वाल्मीकये एतत् पद्यं कथितमासीत्। यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद् रामायणी कथा लोकेषु प्रचरिष्यति। रामायणस्य स्थितिः भूमौ कियान् कालः भविष्यति तद् अनेन पद्येन स्पष्टं भवति। अर्थात् रामायणं चिरन्तनं कालं काव्यं, चिरञ्जीवी काव्यं वर्तते इत्यपि कथने नातिशयोक्तिः वर्तते। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने एतादृशं रामचरितं वर्तते। आदौ राम तपोवनादिगमनमिति एकश्लोकी रामायणं तु प्रसिद्धं वर्तते, किन्तु श्रीरामकरुणामृते एकश्लोकी रामायणरूपेण अन्यदपि एकं पद्यं प्राप्यते। तेन पद्येन अस्माभिः एतस्य व्याख्यानस्य परिसमाप्तिः क्रियते। जन्मादौ क्रतुरक्षणं मुनिपतेः स्थाणोर्धनुर्भञ्जनं वैदेहीग्रहणं पितुश्च वचनोद्धाराटवीगाहनं वैदेहीग्रहणं पितुश्च वचनात् घोराटवीगाहनं कोदण्डग्रहणं खरादिमथनं मायामृगच्छेदनं बद्धाब्धिक्रमणं दशास्य निधनं चैतद्धिरामायणं। तर्हि अद्य अस्माभिः अनया यात्रया महर्षि वाल्मीकेः परिचयः ज्ञातः, तथा च तत्कृतेः रामायणस्य च परिचयः यथा मतिः प्रस्थापितः भवतां पुरस्तात्। अनेन वचसा क्षतयस्तु भवन्त्येव जनानां वदतां ध्रुवं पश्यन्त ज्ञानिनो दोषान् गुणग्राह्या विपश्चिताः। भवद्भिः छात्रैः एतस्माद् व्याख्यानात् गुणग्रहणं कर्तव्यं। रामचरितं ज्ञात्वा रामवत् भाव्यं, रामादिवद् वर्तितव्यं, न रावणादिवत्। अनेन इदं व्याख्यानं सम्पन्नम् अस्माभिः क्रियते इति शम्।